ॐ नमो भगवदेवासुदेवाय श्रीमद्भागवतं तृतीयस्कन्धा अथ सप्तमूध्याय श्रीसुगौवाजा एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुध प्रीणयन्निव भारत्या विदुरः प्रत्यभाषद विदुर उवाच ब्रह्मन् कथं भगवद चिन्मात्रस्याकारिणा लीलया चाभियुज्येरन् निर्गुणस्य गुणा क्रिया क्रीडया मुध्यमूर्भस्य कामश्चि क्रीडिशान्यदा स्वदस्तृप्तस्य च कथं निवृत्तस्य तदान्यत भगवान् विश्वं गुणमय्यात्ममा तया संस्थापयत्येतद्भूय प्रत्यभि दास्यदि देशदः अवस्थाद सुदोऽन्यता अविरुक्तावबोधात्मा स युज्येता जया कथम् भगवानेग एवैष सर्वक्षेत्रेष्वस्थिता अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुद एतस्मिन्मे मनो विध्वन् किद्यते ज्ञानसङ्कटे तन्नः पराणुदविभो कस्मलं मानसं महत् श्रीशुगौवाजा स इत्थं चोदित क्षत्रा तत्त्वजिज्ञासुना मुनि प्रत्याह भगवच्छित्त स्मयन्निव गदस्मया सेयं भगवतो माया यन्न येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुद बन्दनं यदर्थेन विनामुष्य पुंस आत्मविपज्यया प्रदीयत उपद्रष्टुस्वशिरश्चेदनाधिक यथा जले चन्द्रमस कम्बादिस्तत्कृतो गुण दृश्यते सन्नपि सन्नभिद्रष्टुरात्मनो नात्मनो गुण सवैनिवृत्तिधर्मेण वासुदेवानुकम्बया भगवद्भक्तियोगेन तिरोधत्ते शनिरिह यतेन्द्रियो परामोथ द्रष्ट्रात्मनि परे विलीयन्ते तदा क्लेश संसूक्तस्येव कृष्णश अशेषसंक्लेशमं विधत्थे गुणानुवादश्रवणं मुरारे कुतः पुनस्तच्चरणा रविन्ध परागसेवा विदुरवज संच्छिन्न संशयो मह्यं तव सूक्तासिना विभो उभयत्राभि भगवन् मनो मे सम्प्रदावधि साध्येतत् व्याकृतं विद्वन्नात्ममायायनं करे आबाध्यवार्थं निर्मूलं विश्वमूलं न यद्बहि यश्च मूलदमो लोगे यश्च बुद्धे परं गदा तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जना अर्थाभावं विनिश्चित्य प्रदीदस्यापिनात्मना तां चाभि युष्मच्चरणसेवयाहं पराणुदे तस् यत्सेवया मधु दिश रदिरासो भवे तीव्र पादयोर्व्यसनार्दनं दुराबाह्यल्पतपस सेवा वैकुण्ठव यत्रो यत्रोभगीयदे नित्यं देवदेवो जनार्दन पृष्ट्वाग्रे महदादीनि सविकारण्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्रां क्रूरुबाहुकं यत्र विश्व इमे लोका सविकाशं समासदे यस्मिन् दशविधः प्राणसेन्द्रियार्थेन्द्रियस्त्रिवृत् त्वयेरिदो यदो वर्णा स्तुर्वदस् न यत्र पुत्रेश्च पौत्रैश्च न तृभिः सगोत्रजै प्रजा विजित्रा कृदया आसन्याभिरिदं तदं प्रजापदीनां सपदिश्चक्रवेकान् प्रजापदीन् सर्गांश्चैवानुसर्गांश्च मनुन्मन्युन्तराधिपान् एतेषामभिवंशाश्च वंश्यानु चरिदानि च उभज्यदश्च ये लोगा भूमिर्मित्रात्मजासदे तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णया दिव्यङ्मानुषदेवानां सरीसृवपदतृणां वदनसर्गसंव्यूहं गर्भस्ये द्विजो द्विजोद्भिधाम् गुणावतारेर्विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजद श्रीनिवासस्य व्याजक्षोदारविक्रमं वर्णाश्रमविभागांश्च रूपशीलस्वभावथा ऋषीणां जन्मकर्मादि वेदस्य च विकर्षणं यज्ञस्य च विधानानि योगस्य च पद प्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत् उपाकण्ठपदवैषम्यं प्रतिलोमनिवेशनं जीवस्य गदयोश्च यावदीर्गुणकर्मजा धर्मार्थकाममोक्षाणां निमित्यान्यविरोधदा वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्रद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिं दानस्य तपसो वापि पूर्तयो फलम् प्रवा प्रवासस्तस्य यो धर्मो यश्च पुंस उदापदि येन वा भगवान् स्तुष्ये धर्मयो निर्जनार्धना सम्प्रति ददि वा येषाम् एतदाख्या हिचानखा अनुप्रदानां शिष्याणां पुत्राणां च द्विजोत्तमा अनापृष्टमभिभ्रूयोर्गुरवोदीत्सरा तत्त्वानां भगवंस्तेषां कदिथा प्रदितं क्रम तत्रेमं क उपासीरन् क उचित् अनुशेरदे पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद्गुरुशिष्यप्रयोजनं निमित्तानि च तस्येह प्रोक्तान्यघसूरिभिः स्वधो ज्ञानं कुद पुंसाग्यमेव वा एतान् मे पृच्छद प्रश्नान् हरिः कर्म विवृत्सया ब्रूहि मेज्ञस्य मित्रत्वात् अजया नष्टचक्षुष सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानख जीवाभयप्रदा प्रदानस्य न कुर्वीरन् कलामपि श्रीसुगौवाज स इत्थमापृष्टपुराणकल्प कुरुप्रदानेन मुनिप्रदाना प्रवृत्तकर्षो भगवद्गथायां संचोदितस्थं प्रहसन् प्रहसन्निवाह श्रीहरये नमः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमूर्ध्याय सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हरि ओम्